श्रीगणेशाय नमः। शनैश्चर स्तवराजस्तोत्रम्। नारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येयं चकार स्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठेन्नित्यं शौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशु क्रोधनो रौद्रो दीर्घ श्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविशशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्य भयदाता च मृत्युरादित्यनन्दनः। शतभिदृक्षदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः। योगिराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। नारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येयं। चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शरीर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशु क्रोधनो रौद्रो दीर्घ श्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजा कराली च सूर्यपुत्रो रविशशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्य भयदाता च मृत्युरादित्यनन्दनः। शतभिदृक्षदयिता त्रयोदशितिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः। योगिराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनछयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। नारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येयं चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभश्रुति। घ्राणं मे भीषणः पातु। मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शरीर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशु क्रोधनो रौद्रो दीर्घ श्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजा कराली च सूर्यपुत्रो रविशशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैरृतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्य भयदाता च मृत्युरादित्यनन्दनः। शतभिदृक्षदयिता त्रयोदशितिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः। योगिराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः। शमीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनछयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्।